देवता कार्यसिद्ध्यर्थम् सभास्तम्भसमुद्भवम् श्रीनरसिंहम् महावीरम् नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितवामाङ्गम् भक्तानाम् वरदायकम् श्रीनरसिंहम् महावीरम् नमामि ऋणमुक्तये आन्त्रमालाधरम् शङ्खम् चक्राब्जायुधधारिणम् श्रीनरसिंहम् महावीरम् नमामि ऋणमुक्तये स्मरणात् सर्वपापघ्नम् कद्रूजविषनाशनम् श्रीनरसिंहम् महावीरम् नमामि ऋणमुक्तये सिंहनादेन महता दिग्दन्ति भयनाशनम् श्रीनरसिंहम् महावीरम् नमामि ऋणमुक्तये प्रह्लादवरदम् श्रीशम् दैत्येश्वरविदारणम् श्रीनरसिंहम् महावीरम् नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानाम् भक्तानामभयप्रदम् श्रीनरसिंहम् महावीरम् नमामि ऋणमुक्तये वेदवेदान्तयज्ञेशम् ब्रह्मरुद्रादिवन्दितम् श्रीनरसिंहम् महावीरम् नमामि ऋणमुक्तये यत्इदम् पठते नित्यम् ऋणविमोचनसंज्ञितम् अनृणी जायते सद्यो धनम् शीघ्रमवाप्नुयात्।